Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will be chanting Srimad Bhagavad Gita. The Bhagavad Gita encourages us to live life with purity, strength, discipline, honesty, kindness, and integrity in order to find our purpose and to live it fully. 10th chapter Vibhuti Yoga, that is, Yoga of the Divine Manifestation. One who reads, his strength and intellect will increase. Sri Bhagavan Uvacha Bhuya Eva Mahabhavo Shunu Me Paramam Vachaha Yatteham Priya Manaya Vakshami Ita Kamyaya. Sri Bhagavan Uvacha Bhuya Eva Mahabhavo Shunu Me Paramam Vachaha Yatteham Priya Manaya Vakshami Ita Kamyaya. Shri Bhagavanuvacha Bhuya eva mahabhavo shunu me paramam vachaha yatteham priyamanaya vakshami hitakamyaya. Na me viduhu suraganaha prabhavam na maharshayah ahama dirhi devanam maharshinam cha sarvasah. Na me viduhu suraganaha prabhavam na maharshayah ahama dirhi devanam maharshinam cha sarvasah. न मे विधु सुरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वसः. यो मामज मनादिं च वेति लोकमहेश्वरम् असम्मूढः स मर्त्येषु सर्वपापै प्रमुच्यते. यो मामज मनादिं च वेति लोकमहेश्वरम् असम्मूढः स मर्त्येषु सर्वपापै प्रमुच्यते. यो मामजमनादिं च वेति लोकमहेश्वरम् असम्मूढसमर्थेषु सर्वपापै प्रमुच्यते. बुद्धिर्ज्ञानम सम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवोभावो भयं चाभयमेव च. बुद्धिर्ज्ञानम सम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवोभावो भयं चाभयमेव च. बुद्धिर्ज्ञानमसम्मोह क्षमा सत्यं दमः शमः सुखं दुःखं भवोभावो भयं चाभयमेव च. अहिंसा समता तुष्टिस्तपो दानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथक् विदाः. अहिंसा समता तुष्टिस्तपो दानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथक् विदाः. अहिंसा समता तुष्टिस्तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथक् विदाः. महर्षयः सप्त पूर्वे
चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमां प्रजाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमां प्रजाः महर्षय सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमां प्रजाः एतां विभूतिं योगं च मम यो वेति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः एतां विभूतिं योगं च मम यो वेति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः एतां विभूतिं योगं च मम यो वेति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्त सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः अहं सर्वस्य प्रभवो मत्त सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः अहं सर्वस्य प्रभवो मत्त सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गत प्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च मच्चित्ता मद्गत प्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च मच्चित्ता मद्गत प्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थ महमज्ञानजं तमः नाशायाम्यात्मभावस्थो ज्ञानदीपेन भास्वता तेषामेवानुकम्पार्थ महमज्ञानजं तमः नाशायाम्यात्मभावस्थो ज्ञानदीपेन भास्वता तेषामेवानुकम्पार्थ
महमज्ञानजं तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम्। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम्। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम्। यदक्षर पदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्ग बिन्दु मात्राणि पद पादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्य भावेन रक्ष रक्ष नारायण। यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष नारायण। Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and subscribe to show your support.